लिब्रियोफिस राइटर चित्रनिवेशनम् इत्यस्मिन् स्पोकेन ट्यूटोरियल् मध्ये स्वागतम्। अस्मिन् पाठे वयम् इदं पठेम प्रलेखे चित्रसञ्चिका निवेशनम्, राइटर मध्ये तालिका निवेशनम्, राइटर मध्ये परिसन्धि निवेशनम्। अत्र वयम् ऑपरेटिंग सिस्टम् त्वेन GNU लिनक्स लिब्रियोफिस सम्पुट संस्करणं 334 च उपयुञ्ज्महे। लिब्रियोफिस राइटर मध्ये चित्रसञ्चिका निवेशनं कथम् इति पाठेन आरभामहे। अस्माकं resume.odt सञ्चिकाम् उद्घाटयामः। प्रलेखे चित्रं निवेशयितुं प्रथमं resume.odt प्रलेखं नुदतु। अधुना मेनु बार मध्ये इन्सर्ट् पर्यायं नुदतु, ततश्च पिक्चर नुदतु, अन्ते च फ्रॉम् फिले पर्यायं नुदतु। भवान् पश्यति यत् इन्सर्ट् पिक्चर इति संवादपिटक आविर्भूत। अधुना यदि स्वस्य सिस्टम् मध्ये चित्रं रक्षितम् अस्ति तर्हि लोकेशन क्षेत्रे सञ्चिकानाम लिखित्वा तत् चिनोतु। यदि रक्षितं नास्ति तर्हि उत्सर्गेण उपपन्नेभ्य चित्रेभ्य वयम् एकं निवेशयेम। अथ संवादपिटके वामस्थं पिक्चर्स् इति पर्यायं नुदतु। अधुना चित्रेषु एकं नुदतु, अन्ते च ओपेन पर्यायं नुदतु। भवान् पश्यति यत् भवतः प्रलेखे चित्रं निवेशितम्। चित्रस्य आकारं परिवर्तयितुं तच्च रेसुमे मध्ये उपरितनदक्षिणकोणे स्थापयितुं शक्यम्। अथ प्रथमं चित्रं नुदतु। भवान् पश्यति यत् वर्णितकीलाः चित्रे आविर्भवन्ति। कीलेषु एकस्य उपरि कर्सर स्थापयतु। मूषकस्य वामपिञ्जं नुदतु। कर्सर कर्षित्वा चित्रस्य आकारं परिवर्तयतु। परिवर्तनानन्तरं चित्रे नुदतु। सम्पादनस्य उपरिष्टात् दक्षिणकोणं प्रति कर्षतु च। क्लिपबोर्ड अथवा स्कैनर अथवा वीथिकाम् उपयुज्य चित्रनिवेशनं कर्तुं शक्यम्। अग्रे राइटर मध्ये तालिका निवेशनं कथम् इति पठामः। लिब्रियोफिस राइटर स्था तालिका उपयोक्तारं सूच्यांशं सारणीबद्धं कर्तुं समर्थीकरोति। प्रलेखे तालिकां निवेशयितुं भवान् टूलबार मध्ये टेबल चित्रकं नुदतु। तालिकायाः आकारं चिनोतु च, अथवा इदं भवान् मेनु बारस्थ इन्सर्ट् पर्यायेण कर्तुं शक्नोति। एजुकेशन डिटेल्स् शीर्षकस्य अधः तालिकां निवेशयितुं तत् शीर्षकस्य अधः कर्सर स्थापयतु। अधुना मेनु बार मध्ये इन्सर्ट् पर्यायं नुदतु, ततश्च टेबल्स् पर्यायं नुदतु। इदं कतिपय क्षेत्रयुतं संवादपिटकम् उद्घाटयति। नेम क्षेत्रे तालिकायाः नाम रेसुमे टेबल इति कुर्मः। साइज़ शीर्षकस्य अधः कॉलम्न्स् क्रमाङ्कः 2 स्थापयामः। रोव्स क्षेत्रे ऊर्ध्वबाणं नुदतु। रोव्स क्रमाङ्कः 4 इति वर्धयतु। इत्थं भवान् कॉलम्न्स् तथा च रोव्स इति अनयोः ऊर्ध्वतनम् अधस्तनं च बाणम् उपयुज्य तालिकायाः आकारं वर्धयितुं न्यूनीकर्तुं वा शक्नोति। अधुना संवादपिटके ऑटो फॉर्मेट् पिञ्जं नुदतु। इदं नूतनं संवादपिटकम् उद्घाटयेत् यत्र भवान् यदृच्छया तालिका प्रारूपं चेतुं शक्नोति। राइटर प्रारूपं चेतुं विविध पर्यायान् प्रददाति। वयं फॉर्मेट् मध्ये नोने पर्यायं नुदामः, ततश्च ओक पिञ्जं नुदामः। पुनः ओक पिञ्जं नुदतु। भवान् पश्यति यत् स्तम्भद्वययुता तालिका पङ्क्तिचतुष्टयं च शीर्षकस्य अधः निविष्टम्। अधुना वयं तालिकायां यं कमपि सूच्यांशं कोष्टकप्रारूपे लेखितुं शक्नुमः। यथा प्रथमपङ्क्त्याम् एकं कक्षं नुदतु, तालिकायाः च प्रथमस्तम्भं नुदतु। वयमत्र सेकेण्डरी स्कूल एक्जामिनेशन् टङ्कयामः। अधुना समीपस्थं कक्षं नुदतु। 93% लिखतु च। इत्थम् इदं दर्शयति यत् रमेशः माध्यमिकशालीय परीक्षायां 93% गुणान् प्राप्नोत्। इत्थमेव वयम् अग्रिम शैक्षणिकवृत्तं तालिकायां टङ्कयितुं शक्नुमः। यस्मिन् वयं सेकेण्डरी स्कूल एक्जामिनेशन् टङ्कितवन्तः तस्य कक्षस्य अधस्तनकक्षं नुदतु। अत्र वयं हाइयर सेकेण्डरी स्कूल एक्जामिनेशन् इति लिखामः। समीपस्थे कक्षे च 88% इति लिखामः। अग्रिमकक्षम् अभिगन्तुं तृतीयपङ्क्त्यां प्रथमकक्षं नुदतु, अथवा कक्षात् कक्षं प्रति नेतुं भवान् tab कीलं नुदितुं शक्नोति। अथ tab नुदतु। ग्रेजुएशन टङ्कयतु। समीपस्थे कक्षे 75% गुणान् टङ्कयतु।
अन्ते अन्तिमपङ्क्त्यां प्रथमकक्षे वयं पोस्ट ग्रेजुएशन इति शीर्षकं टङ्कयाम, समीपस्थे कक्षे च 70% इति। वयं पश्याम यत् रेजुमे मध्ये तालिका शैक्षणिकवृत्तेन सह आविर्भवति। तालिकाया अन्तिमकक्षे कर्सर स्थापयाम। अधुना वयं अधिकपङ्क्तिं योजयितुम् इच्छामः चेत् तालिकाया अन्तिमपङ्क्तेः अधः कीलफलके tab कीलं नुदतु। भवान् पश्यति यत् नूतनपङ्क्तिः निवेशिता। तालिकाया वामभागे वयं प्राप्तं पदवीं PhD इति टङ्कयाम। दक्षिणभागे च प्राप्तान् गुणान् 65% इति टङ्कयाम। अथ वयं पश्यामः यत् बाणे अन्तिमकक्षे स्थापिते सति एकस्याः अधः अन्यां नूतनपङ्क्तिं योजयितुं tab कीलः बहु उपयुक्तः भवति। tab shift tab च उपयुज्य तालिकायां कक्षं कक्षं प्रति सञ्चरणं शक्यम्। ऑप्टिमल कोलम्न विड्थ इति पर्यायः तालिकायाः अन्यत् वैशिष्ट्यं यत् तत् स्वतः एव कक्षस्य विषयानुगुणं स्तम्भविस्तारं समीकरोति। तालिकायाः द्वितीये अथवा दक्षिणभागस्थ स्तम्भे एनं विशेषम् अन्वेतुं प्रथमं द्वितीये स्तम्भे कुत्रापि कर्सर नुदतु, स्थापयतु च। अथ अन्तिमकक्षे 65 इत्यस्मात् अनन्तरं कर्सर स्थापयाम। अधुना मेनु बार मध्ये टेबल मेनु नुदतु, ततश्च ऑटोफिट पर्यायं प्रति गच्छतु। पटले यत् मेनु आविर्भवति तत्र ऑप्टिमल कोलम्न विड्थ पर्यायं नुदतु। भवान् पश्यति यत् स्तम्भविस्तारः स्तम्भस्थकक्षस्य विषयानुगुणं स्वयमेव समीभवति। कस्यापि स्तम्भस्य कृते इदं तथैव कर्तुं शक्यम्। तालिकायाः कृते विविधप्रकारकसीमाः विन्यासयितुं शक्याः। तालिकायां सर्वथा सीमाः न स्युः, अन्तःसीमाः स्युः अथवा बहिर्सीमाः भवितुम् अर्हन्ति। एतदर्थं मुख्यमेनु मध्ये टेबल tab, टेबल प्रॉपर्टीज तथा च योग्यं पर्यायं चेतुं बॉर्डर्स् tab पर्यायं चिनोतु। अग्रे वयं परिसन्धिः कथं निर्मातव्यः इति पठामः। परिसन्धीन् अनुकर्ता परिपाठ्यं सञ्चारयितुं गवेषयितुं वा उक्तः भवति। परिसन्धिः नाम प्रलेखस्य सङ्केतः यं वाचकः साक्षात् अनुकर्तुं शक्नोति अथवा तत् स्वतः एव अनुकरोति। परिसन्धिः सम्पूर्णं प्रलेखम् अथवा तत्रस्थं विशिष्टम् अंशं निर्दिशति। सञ्चिकायां परिसन्धेः निर्माणात् पूर्वं वयं प्रथमं परिसन्धियुतं प्रलेखं निर्मापयामः। अथ टूल बार मध्ये न्यू चित्रकं नुदतु। नूतन अक्षरप्रलेखः उद्घटति। अत्र वयं हॉबीज निमित्तं तालिकां निर्मापयामः। हॉबीज इति शीर्षकं लिखामः। एंटर कीलं नुदतु। अधुना वयं कतिचन अभिरुचिन् एकस्य अधः एकं लिखामः, यथा लिसनिंग टू म्यूजिक, प्लेइंग टेबल टेनिस, पेंटिंग। अत इमां सञ्चिकां रक्षामः। टूलबार मध्ये सेव चित्रकं नुदतु। नेम क्षेत्रे सञ्चिकानाम हॉबी टङ्कयामः। सेव इन फोल्डर मध्ये अधस्तनबाणं नुदतु। डेस्कटॉप पर्यायं नुदतु च। अधुना सेव पिञ्जं नुदतु। सञ्चिका उत्पीठे रक्षिता भवेत्। अधुना वयं इमां सञ्चिकां पिदधामः। अधुना resume.odt सञ्चिकायां परिसन्धिं निर्मापयामः, यः एतं प्रलेखम् उद्घाटयेत्। अधुना वयं शिक्षणवृत्तयुतायाः तालिकायाः अधः हॉबीज इति शीर्षकं लिखामः। हॉबीज इति शब्दं परिसन्धिं कर्तुं प्रथमं शीर्षकेण सह एव कर्सर कर्षित्वा हॉबीज इति शब्दं चिनोतु। अधुना मेनु बार मध्ये इन्सर्ट् मेनु नुदतु, ततश्च हाइपरलिंक पर्यायं नुदतु। एकः संवादपिटकः उद्घटति यत्र इंटरनेट, मेल्स् एण्ड न्यूज़, डॉक्युमेंट, न्यू डॉक्युमेंट चादि पर्यायाः सन्ति। टेक्स्ट डॉक्युमेंट निमित्तं परिसन्धिं निर्मापयन्तः वयं डॉक्युमेंट पर्यायं नुदामः। अधुना पाथ क्षेत्रे ओपेन फाइल पिञ्जं नुदतु। अस्माभिः यः नूतनः प्रलेखः निर्मितः आसीत् तम् अभिगन्तुं संवादपिटके डेस्कटॉप पर्यायं नुदामः। अधुना hobby.odt पर्यायं नुदतु, ततश्च ओपेन पिञ्जं नुदतु। भवान् पश्यति यत् पाथ क्षेत्रे सञ्चिकायाः सङ्केतः निवेशितः। अप्लाई क्षेत्रे नुदतु,
ततश्च क्लोज़ पिञ्जं नुदतु। भवान् पश्यति यत् हॉबीज शब्दः अधोरेखितः नीलवर्णितः च अस्ति, अतः असौ शब्दः अधुना परिसन्धिः अस्ति। हॉबीज इति शीर्षके कर्सर स्थापयतु। कंट्रोल कीलं मूषकस्य वामपिञ्जं च युगपत् नुदतु। भवान् पश्यति यत् अभिरुचिविषययुता सञ्चिका उद्घटति। तथैव भवान् चित्राणां जालपुटानां च कृते अपि परिसन्धीन् निर्मातुं शक्नोति। अत्र लिब्रियोफिस राइटर विषयकं स्पोकेन ट्यूटोरियल् समाप्यते। अस्माभिः पठितं संक्षेपेण प्रलेखे चित्रसञ्चिका निवेशनं, राइटर मध्ये तालिका निवेशनं, राइटर मध्ये परिसन्धि निवेशनम्। व्यापिका परीक्षा practice.odt उद्घाटयतु। सञ्चिकायां चित्रं निवेशयतु। स्तम्भद्वयेन पङ्क्तित्रयेण च युतां तालिकां निवेशयतु। यदा भवान् सञ्चिकास्थं चित्रं नुदति तदा www.google.com जालपुटम् उद्घाटयितुं परिसन्धिं निर्मातु। अस्मिन् संधाने उपलब्धं चलच्चित्रं पश्यतु। इदं स्पोकेन ट्यूटोरियल् प्रकल्पं संक्षेपयति। यदि भवत्सविधे उत्तमं बैण्डविड्थ नास्ति तर्हि अवारोप्य भवान् द्रष्टुं शक्नोति। वयं स्पोकेन ट्यूटोरियल्स् उपयुज्य कार्यशालाः आयोजयामः। वयं ऑनलाइन् परीक्षाम् उत्तीर्णेभ्यः प्रमाणपत्रम् अपि दद्मः। अधिकज्ञानार्थं contact@spoken-tutorial.org इत्यत्र लिखतु। स्पोकेन ट्यूटोरियल् इति तल्क् तो a टीचर प्रकल्पभागः, यः नेशनल मिशन ओन् एजुकेशन थ्रौघ आईसीटी म्हृद् भारतसर्वकारेण साहाय्यीकृतः। अस्य अधिकज्ञानं spoken-tutorial.org/nmeict-intro इत्यत्र उपलभ्यते। एतत् पाठार्थं घाग नन्दिन्या योगदानं कृतं। संपर्कार्थं धन्यवादाः।